ईश्वरः परमः कृष्णः सच्चिदानन्द विग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणम् चिन्तामणि प्रखरसद्मसुकल्पवृक्ष लक्षावृतेषु सुरवीरविपालयन्तम् लक्ष्मीसहस्रशतसम्भ्रमसेव्यमानम् गोविन्दमादिपुरुषम् तमहम् भजामि वेदम् प्रणन्तमरविन्ददलायताक्षम् बर्हावतम् समसिताम्बुलसुन्दराङ्गम् गन्धत्वकोटिकमनीयविशेषशोभम् गोविन्दमादिपुरुषम् तमहम् भजामि आलोलचन्द्रचलसद्वनमाल्यवंशी रत्नाङ्गदम् प्रणयतेलि कलाविलासम् श्यामम् त्रिमङ्गललितम् नियतप्रकाशम् गोविन्दमादिपुरुषम् तमहम् भजामि अङ्गादि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरम् जगन्ति आनन्दचिन्मय सदुज्ज्वल विग्रहस्य गोविन्दमादिपुरुषम् तमहम् भजामि अद्वैतम् तथापि मनसो मुनिपुङ्गमाना सोऽप्यस्ति यत्र पदसीम्य विचिन्त्य तत्त्वे गोविन्दमादिपुरुषम् तमहम् भजामि एकोऽप्यसौ रचयितुम् जगदण्डकोटिम् यच्छक्तिरस्ति जगदण्डचयायदण्डः अण्डान्तरस्तपरमाणुचयान्तरस्तम् गोविन्दमादिपुरुषम् तमहम् भजामि यद्भावभावितनियोमनुजास्तथैव सम्प्राप्य रूपमनिमासनयानभूषाः सूक्तैर्यमेव तो गोविन्दमादिपुरुषम् तमहम् भजामि प्रेमाञ्जनच्युरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यंशापसुन्दरमचिन्त्य गुणस्वरूपम् गोविन्दमादिपुरुषम् तमहम् भजामि रामादिमूर्तिषु कला नियमेन तिष्ठन् नानावतारमकरोत् भुवनेषु किन्तु कृष्णः स्वयम् समभवत् परमः कुमार्यो गोविन्दमादिपुरुषम् तमहम् भजामि यस्य प्रभाप्रभवतो जगदण्डकोटि कोटिष्वशेषवसुदादिविभूतिभिन्नम् तद्ब्रह्मनिष्कलमनन्तमशेषभूतम् गोविन्दमादिपुरुषम् तमहम् भजामि माया हि यस्य जगदण्डशतानि सूते
त्रैगुण्यतद्विषयामि आनन्दचिन्मयरसात्मकया मनस्सु यप्राणिनां प्रतिफलम् स्मरतामुपेत्य लीलायितेन भुवनादिजयत्यजस्रम् गोविन्दमादिपुरुषम् तमहम् भजामि गोलोकनाम्नि जगाम्नितले जगस्य देवी महेश हरिनाम सुतेषु तेषु ते प्रभावनिचया त्रिविराश्चयेन गोविन्दमादिपुरुषम् सृष्टिस्थितिप्रलयसाधनशक्तिरेका सा एव यस्य भुवनानि विभपुरुषम् तमहम् भजामि क्षीरम् यथा गतिविकारविशेषयोगा सञ्जायतेन हि ततः पृथगस्ति हेतोः यशम्भुतामपि तथा समुपैति कार्यात् गोविन्दमादिपुरुषम् तमहम् भजामि दीपाचिरेव हि दशान्तरमभ्युपेत्य दीपायते विवृतहेतु समर्थम् लक्ष्मीसहस्रशतसम्भ्रमसेव्यमानम् गोविन्दमादिपुरुषम् तमहम् भजामि वेणुम् क्वणन्तमरविन्ददलाय दाक्षम् बर्हावतम् समसिताम्बुरसुन्दराङ्गम् कन्दर्पकोटिकमनीयविशेषशोभम् गोविन्दमादिपुरुषम् तमहम् भजामि आलोलचन्द्रकलसद्वनमाल्यभङ्ग्यम् गमनमपि वंशी प्रियसखि चिदानन्दम् ज्योतिःपरमपि तदा स्वाद्यमपि च स यत्र क्षीराब्धिः स्रवति सुरभिद्यत्र सुमहान् निमेषाद्वाख्यो वा वजति न हि यत्र चिन्मयसदुज्ज्वलविग्रहस्य गोविन्दमादिपुरुषम् तमहम् भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आदिपुरुषम् तमहम् भजामि पन्तास्तु कोटिशतवत्सरसम्प्रगम्यो वायोरथापि मनसो मुनिपुङ्गमाना सोऽप्यस्ति यत्र पदसिंहविचिन्त्यगत्वे गोविन्दमादिपुरुषम् तमहम् भजामि एकोऽप्यसौ रचयितुम् जगदण्डकोटिम् यच्छक्तिरस्ति जगदण्डचयायदन्तः अण्णान्तरस्तपरमानुचयान्तरस्थम् गोविन्दमादिपुरुषम् तमहम् भजामि गोविन्दमादिपुरुषम् तमहम् भजामि प्रेमाञ्जनच्छुलितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यम् च गोविन्दमादिपुरुषम् तमहम् भजामि यस्य प्रभाप्रभवतो एव यस्य भुवनानि विभक्तिदुर्गा इच्छानुरूपमपि यस्य च चेष्टते सा गोविन्दमादिपुरुषम् तमहम् भजामि क्षीरम् यथा ददिविकारविशेषयादिपुरुषम् तमहम् भजामि यः कारणान्नम जले भजति स्म योग निद्रापापनिदयस्तु दयस्तपांसि ब्रह्मादिकीलपतगावदयश्च जीवा यद्दत्तमात्रविभव प्रकटप्रभाव गोविन्दमादिपुरुषम् यस्मिन्द्रगोपमकवेन्द्रमहोत्सवकर्म बन्धानुरूपफलभाजनमातनोति कर्माणि निर्दहति किन्तु च भक्तिभाजाम् गोविन्दमादिपुरुषम् तमहम् भजामि यम् क्रोधकामसहि सञ्चिन्त्य तस्य सदृशीम् तनुमापुरेते गोविन्दमादिपुरुषम् तमहम् भजामि श्रियकान्ता कान्तः परमपुरुषः कल्पतरवो तुमा भूमिश्चिन्तामणीगणमयीतोऽयमृतम् कथागानम् नाट्यम् गमनमपि वंशी प्रियसखि चिदानन्दम् ज्योतिः परमपि तदा स्वाद्य